च नमः पर्णाय च पर्णसदाय च नमः गुरुहाराय च विदते च नमः आहिदते च प्रकिदते च नमः गुरुभ्यो धर्मजो नमो नमो वाक्येभ्यो देवानां गुरुहृदयेभ्यो नमो विचिन्वतेभ्यो नमो विचिन्वतेभ्यो नमः आदिदेवेभ्यः द्रापे अन्धस्वदे दर्शनीललोहिता आसां प्रजानां मेघां पशूनां माभिर्मारों मोचनः किञ्चना ममता इमान्द्राय तवसे भवतिने जयद्वीराय प्रवरामहे मदीहि जदा नमसधिपदे चतुर्पदे विश्वाम्बरं ग्रामे अस्मिन्ननातुरं मा जाते रुद्रजीवातनोः जीवा विद्वाहा भेगजी शिवा रुद्रस्रमे घजी दयानो ऋणजीवसे परिणो रुद्रस्ये द्विवेणतो वर्धते चतुर्मतिरायोः भगवतन्वमेढतो गायतनयाय वृणामि घृतमश्वतमशिवो